प्रत्यक्षदैवं प्रतिबन्धनाशनं सत्यस्वरूपं सकलार्तिनाशनं सौख्यप्रदं शान्तमनोज्ञानरूपं साईनाथं सद्गुरुं चरणं नमामि। भक्तवनं भक्तिमतां शुभजनं मुक्तिप्रदां भक्तमनोहरं विभुं ज्ञानसुशीलरूपिणीं साईनाथं सद्गुरुं चरणं नमामि। कारुण्यमूर्ति करुणायतक्षं करारेमभ्यार्थितदासवर्गं कामादिषद्वर्गजितं वरेण्यं साईनाथं सद्गुरुं चरणं नमामि। वेदान्तवेद्यविमलान्तरङ्गं ध्यानादिरूढं वरसेव्य सद्गुरुं त्यागी महल सापति सेविताग्रं साईनाथं सद्गुरुं चरणं नमामि। पत्रिग्रामे जातं वरशिरदिग्रामनिवासं श्रीवेङ्कटेशमहर्षि शिष्यं शङ्करं शुभकरं भक्तिमतां साईनाथं सद्गुरुं चरणं नमामि।